महत्सुराजवंशेषु गुणैः समुदितेषु च जातान् दिव्यास्त्रविदुषः शक्रप्रतिमतेजसः धर्मेण पृथिवीं जित्वा यज्ञैरिष्ट्वात्तदक्षिणैः अस्मिन् लोके यशः प्राप्य ततः कालवशङ्गताः वैन्यं महारथं वीरं सृञ्जयं जयतां वरं सुहोत्रं रन्ति देवञ्च कक्षीवन्तं तथौषिजं बहल्लिकं दमनं शैव्यं शर्यातिमजितं जितं विश्वामित्रममित्रघ्नम् अम्बरीषं महाबलम् मरुत्तं मनुमिक्ष्वाकुं गयं भरतमेव च रामं दाशरथिं चैव शशबिन्दुं भगीरथं ययातिं शुभकर्माणं देवैर्यो याजितः स्वयम् चैत्ययूपाङ्किता भूमिर्यस्येयं सवनाकरा इति राज्ञां चतुर्विंशत् नारदेन सुरर्षिणा पुत्रशोकाभितप्ताय पुरा शैब्याय कीर्तितः तेभ्यश्चान्ये गताः पूर्वं राजानो बलवत्तराः महारथा महात्मनः सर्वैः समुदिता गुणैः पूरु कुरुयदुशूरो विश्वगश्वो महाधृति अनेना युवनाश्वश्च कुकुस्थो विक्रमी रघुः विजिति वितिहोत्रश्च भवश्वेतो बृहत्कुरुः उशीनरः शतरथः कङ्को दुलिदुहो द्रुमः दम्भोद्भवः परो वेनः सगरः संकृतिर्निमिः